श्रीगणेशभुजङ्गप्रयातस्तोत्रं दण्डवत् पद्मपादम् लसत्तुन्दिलाङ्गोपरि व्यालहारं गणाधीशमीशानसूनुं तमीडे ध्वनिध्वं सविनाल्लयोल्लासिवक्त्रं स्फुरच्छुण्डदण्डोल्लसद्बीजपुरं गलद्गण्डसौगन्ध्यलोलालिमालं गणाधीशमीशानसूनुं तमीडे प्रकाशजपारक्तरत्नप्रसून प्रवाल प्रभातारुणज्योतिरेकम् प्रलम्बोदरं वक्रतुण्डैकदन्तं गणाधीशमीशानसूनुं तमीडे विचित्रस्फुरद्रत्नमाला किरीटं किरीटोज्ज्वलश्चन्द्ररेखा विभूषैकभूषं भव सहेतुं गणाधीशमीशानसूनुं तमीडे ुदं वल्लरी दृश्यमूलो चलद्भ्रूलता विभ्रमभ्राजदक्षं मरुत्सुन्दरी चामरै सेव्यमानं गणाधीशमीशानसूनुं तमीडे स्फुरन्निष्टरालोलपिङ्गाक्षितारं कृपा कोमलोदारलीलावतारम् कलाबिन्दुगङ्गेयते योगिवत्यैः गणाधीशमीशानसूनुं तमीडे यमेकाक्षरं निर्मलं निर्विकल्पं गुणातीतमानन्दमाकारशून्यं परम्पारमोङ्कारमाम्नाय गर्भं वदन्ति प्रगल्भं पुराणं तमीडे चिदानन्दसान्द्राय शान्ताय तुभ्यं नमो विश्वकर्त्रे चा तुभ्यं नमो नन्तलीलाय कैवल्यभासे नमो विश्वबीजप्रसेदेशसूनो इमं सुस्तवं प्रातरुत्थाय भक्त्या पठेद्यस्तु लभेत् सर्वकामान् गणेशप्रसादेन सिद्ध्यन्ति वाचो गणेशे विभो दुर्लभं किं प्रसन्ने गणेशे विभो दुर्लभं किं प्रसन्ने इति श्री आदिशङ्कराचार्यविरचिता श्रीगणेशभुजङ्गप्रयातस्तोत्रं सम्पूर्णम्